ନମସ୍କାର, ସୁପ୍ରଭାତ। ଆସନ୍ତୁ, ସୁନ୍ଦର ଦିନଟିକୁ ଆରମ୍ଭ କରିବା ଭଗବାନଙ୍କ ନାମ ନେବା ସହିତ ସୂର୍ଯ୍ୟ ନମସ୍କାର ଅଭ୍ୟାସ କରିବା। ଆମେ ଏଥିପାଇଁ ପ୍ରତିଦିନ ଅଭ୍ୟାସ କରିବା, କାରଣ ନିଜର ସ୍ୱାସ୍ଥ୍ୟକୁ ବା ନିଜକୁ ଫିଟ୍ ରଖିବା ଆମର ପ୍ରଧାନ କର୍ତ୍ତବ୍ୟ। ଆସନ୍ତୁ ଆରମ୍ଭ କରିବା। ଓମ୍ ସର୍ବେ ଭବନ୍ତୁ ସୁଖିନଃ, ସର୍ବେ ସନ୍ତୁ ନିରାମୟା, ସର୍ବେ ଭଦ୍ରାଣି ପଶ୍ୟନ୍ତୁ, ମା କଶ୍ଚିत् ଦୁଃଖଭାଗ୍ ଭବେତ୍। ॐ भूर्भुवस्वः, तत्सवितुर्वरेण्यं, भर्गो देवस्य धीमहि, धियो यो न प्रचोदयात्। ॐ ओजोऽसि ओजं मे देहि, ॐ तेजोऽसि तेजं मे देहि, ॐ वीर्यमसि वीर्यं मे देहि। ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पुष्पे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, अर्काय नमः, ॐ भास्कराय नमः, ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पुष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः, ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पुष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, भास्कराय नमः, ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, खगाय नमः, ॐ पुष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, सावित्रे नमः, ॐ अर्काय नमः, भास्कराय नमः, ॐ मित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, खगाय नमः, पुष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, अर्काय नमः, भास्कराय नमः, ॐ मित्राय नमः, रवये नमः, सूर्याय नमः, भानवे नमः, खगाय नमः, ॐ पुष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, आदित्याय नमः, ॐ सावित्रे नमः, अर्काय नमः, ॐ भास्कराय नमः।